ॐ शर्मचन्दनचर्चितो जलवपु शुक्लाम्बरा मल्लिका मालालङ्कृतकुण्डला परिलसन्मुक्तावली शोभिता सर्वज्ञाननिदानपुस्तकधरा रुद्राक्षमालाकरा वाग्देवी वदनाम्बुजे वसतु मे त्रैलोक्यमाता चिरम् मुखं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ओम तत्सत्। श्रीकृष्णार्पणमस्तु। भाद्र कृष्ण एकादशी कथा। युधिष्ठिर उवाच भाद्रस्य कृष्णपक्षे तु किं नाम एकादशी भवेत् एतदिच्छाम्यहं श्रोतुं कथयिष्यो जनार्दनः। श्रीकृष्ण उवाच शृण्वस्वैकं राजन् कथयिष्यामि विस्तरात्। अजानाम्नीति विख्याता सर्वपापप्रणाशिनिः पूजयित्वा ऋषिकेशं व्रतं तस्य करोति यः पापानि तस्य नश्यन्ति व्रतस्य श्रवणादपि। नाता परतराल्लोकाद्वया हितावः सत्यमुक्तमया होतन्न सत्यं भाषितं मम। हरिश्चन्द्र इति ख्यातो बभूव नृपति पुरा चक्रवर्ती सत्यसन्धः समस्ताया भुवपतिः। कस्यपि कर्मणो योगात् राज्यभ्रष्टो बभूवश विक्रीय वनिता पुत्रं सचकारात्मविक्रयम्। पुलकस्य तदा सत्त्वं गतो राजा सपुण्डकिल सत्यमालभ्य राजेन्द्रामृतचैलापहारकः। शोभवन् नृपति श्रेष्ठो न सत्याचरितस्तथा एवं गतस्य नृपतिर्बहवो वत्सरा गतः। ततश्चिन्तापरो राजा बभूवात्यन्तदुःखितः किं करोमि कु गच्छामि निष्कृतिर्मे कथं भवेत् इति चिन्तयतस्तस्य मग्नस्य विजनालवेः। राजग्राममुनिः कश्चित् ज्ञात्वा राजानमातुरम् परोपकारणार्थाय निर्मितो बर्मणा द्विजा शतं दृष्ट्वा द्विजवरं ननाम नृपसत्तमः। कीर्ताञ्जलिपुटो भूत्वा गौतमस्य गर्तस्थितः कथयामास वृत्तान्तम् आत्मनो दुःखसंयुतम्। श्रुत्वा नृपतिवाक्यानि गौतमो विस्मयान्वितः उपदेश नृपतय व्रतस्य मुनिर्ददौ। मासी भाद्रपदे राजन् कृष्णपक्षे तु शोभना एकादशी समायाता अजानाम्न्यति पुण्यदः। तस्य कुर्व्रतं राजन् पापनाशो भविष्यति तव भाग्यवशादेशं सप्तम्यन्नि समागतः। उपवास परो भूत्वा रात्रौ जागरणं कुरु एवं तस्य व्रते चूर्णे सर्वपापक्षयो भवेत्। तव पुण्यप्रभावेण चागतोऽहं नृपोत्तम इत्येव कथयित्वा तो मुनिरत्नरथीयतः। मुनिवाक्यनृपं श्रुत्वा चकार व्रतमुत्तमं कृते तस्मिन् व्रते राज्ञ पापस्यन्तो भवत्क्षणात्। श्रूयतां राजशार्दूलः प्रभावस्य व्रतस्य च यद्दुःखं बहुविर्वर्षै भोक्तव्यं तत्क्षयो भवेत्। निस्तीर्णदुःखो राजासीत् व्रतस्य प्रभावतः पत्न्या सह समयोगं पुत्रजीवनमापशः। देवदुन्दुभयो नेदु पुष्पवर्षमबुद्धिवः एकादश्यां प्रभावेण प्राप्तं राज्यमकण्टकम्। स्वर्गे लेभे हरिश्चन्द्र सपुरा सपरिच्छदः इदृग्विधं व्रतं राजन् ये कुर्वन्ति द्विजोत्तमः। सर्वपापविनिर्मुक्तस्त्रिदिवं यन्ति ते ध्रुवम् पठनश्रवणाद्राजन् अश्वमेधफलं लभेत्। जय जय श्री भविष्योत्तर पुराणे श्री कृष्णार्जुन संवादे भाद्रपद कृष्णे अजानाम एकादशी महात्म्यं सम्पूर्णम्। ओम उपनयतु मंगलम वा सकल जगन्मंगलालय श्रीमन् दिनकर किरण निबोधित नवनलिनदल निवेक्षण कृष्ण तत्रैव गंगा यमुना च तत्र गोदावरी सिन्धु सरस्वती च
सर्वाणि तीर्थानि वसन्ति तत्र यत्राच्युतोदारकथा प्रसंगा काले वर्षतु पर्जन्या पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्रह्मणा सन्तु निर्भया अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः निर्धना सदना सन्तु जीवन्तु शरदं शतम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुतास्तन्वन्ति दिव्यस्तवैर्वेदैरङ्गपद कर्मोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यश्चन्तं न विदुः सुरगणा देवाय तस्मै नमः। ओम श्री कृष्णार्पणमस्तु। हरे नमः।